यस्ते मन्यापि तत्तच्च सायकसः ओडपुष्यति विष्टमानिषक् साह्यापदा समार्यन्तयाजुना सहस्रतेन सहसा सहस्तता मन्युरिन्द्रो मन्युरेपासदेवो मन्युर्होता वरुणो जातवेदाः मन्यो विष ईळते मानुषीर्या पाहिना मन्यो तपसा सजोषाः अभीः मन्या तपसस्तवीयां तपसा जुजा विदिहि शत्रून् अमित्रः वृत्रः दस्युहाच विश्वापशून्यापरात्तन्नः संहिमल्या अभिभूत्योजास्तजम्भोर्भामा अभिमादिशः विश्वदर्शनिस्सहुरिस्सः वानस्मास्कोजः पृतनासुधेहि अभागस्तन्नभपरेतो अस्मितभक्रत्वादभिषश्च प्रदेतः तन्त्वामन्नाक्रतुज्जहीलाहं स्वातनूर्बलदेयाय मेहि अयन्ते अस्त्युपमेह्यर्वान् प्रतीतीतिस्तहुरे विस्तधायः मन्या वज्रन्नभिमामाववृत्स्वहनावदस्सु हृदपोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूति शुभोऽपि ते धरुणं मध्व अग्रभवापुपांशप्रथमापि पावा तया मन्नो सरथमारुडन्तो हर्षमाणासोऽधुषितापरुत्का तिग्मेषव आयुधा संशिशान अभिप्रयन्तु नराग्निरूपाः अग्निरिव मन्नात्युषितस्तहस्रसेनानीं नस्तहुरे हूत एधि हत्वा ये शत्रूनु विभजस्त वेद ओजो विमानो विमृतोनुदस्व सहस्तमन्ना अभिमादिमस्ते रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजानन्वारुरुद्रे वशीवसंनयस एकजत्वम् एको बहूनामसिमल्लवीलिता विषम् युधजे संशिशाति अकृत्तरित्वया युजा भजन्जुमन्तम् घोषम् विजयाय कृण्महे विदेशकृन्द्रैवानवभ्रवो ओस्माकम् मल्ला अधिपा भवेखा प्रियन्ते नाम सहुरे गृणीमसि विद्वासमुत्संगता बभूथा अभूत्या सहजावज्ञसायकसः विभस्य बभूत उत्तरम् कृत्वा नामल्ला सहमेत्येधि महाधनश्च पुरुहूत संसृजी संसृष्टम् धनमुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः वियन्तधानाहृदेषु शत्रवः पराजितासो अपनिलयन्ताम्